अथ त्रयोदशोऽध्यायः। विदुर जी के उपदेश से धृतराष्ट्र और गांधारी का वन में जाना। सूत उवाच विदुरस्तीर्थयात्रायाम् मैत्रेय्यादात्मनो गतिम् ज्ञात्वा गान्धास्तिनापुरम् तया वाप्तविवित्सितः यावत् कृतवान् प्रश्नान् शताकोशारवाग्रतः जातैक भक्ति गोविन्दे तेभ्यश्चोपररामः तम् बन्धुमागतम् दृष्ट्वा धर्मपुत्र सहानुजः धृतराष्ट्रो युयुत्सुश्च सूता शारद्वत पृथा गान्धारे द्रौपदी ब्रह्मन् सुभद्रा चोत्तरा कृपे अन्याश्च जामया पाण्डो ज्ञातया ससुता स्त्रियः प्रत्युजग्मो प्रहर्षेण प्राणम् तन्व इवागतम् अभिसङ्गम्य विधिवत् परिष्वङ्गाभिवादने ममचो प्रेम बाष्पौघम् विरहोत्कण्ठ्यत्कातराः राजा तमहर्हयाञ्चक्रे कृतासन परिग्रहम् तम् भुक्तवन्तम् विश्रान्तम् आसीनम् सुखमासने प्रस्रयावनतो राजा प्राह तेषाम् च शृण्वताम् युधिष्ठिर उवाच अपि स्मरतनो युष्मत् पक्षच्छाया समेधितान् विपद्गणाद्विषज्ञाज्ञा मोचिता यत्समात्रिकाः कया वृत्त्या वर्तितम् वश्चरद्विच्छितिमण्डलम् तीर्थानि क्षेत्रमुख्यानि सेवितानिह भूतले भवद्विदा भागवतास्तीर्थ भूता स्वयम् विभो तीर्थे कुर्वन्ति तीर्थानि स्वान्तस्थेन गदाभृता अपि न सुहृदस्ततात बान्धवा कृष्णदेवताः दृष्टा श्रुता वा यदव स्वपुर्याम् सुखमासते इत्युक्तो धर्मराजेन सर्वम् तत् समवर्णयत् यथानुभूतम् क्रमशो विना यद् कुलक्षयम् नन्वप्रियम् दुर्विषहम् नृणाम् स्वयमुपस्थितम् नावेदयत् सकर्णो दुःखितान् द्रष्टुमक्षमः कञ्चित् कालमथावासेत् सत्कृतो देववत्सुखम् भ्रातुर्ज्येष्ठस्य श्रेयस्कृत् सर्वेषाम् प्रीतिमावहन् अबिबद्धर्यमादण्डम् यथा वदगकारिषु यावददार शूद्रत्वम् शापाद्वर्षाशतम् यमः युधिष्ठिरो लब्धराज्यो दृष्ट्वा पौत्रम् कुलन्धरम् भ्रातृभिर्लोकपालाभे मुमुदे परया स्त्रिया एवम् गिर्हेषु सक्तानाम् प्रमत्तानाम् तदीहया अत्यक्रामदविज्ञातः कालः परमदुस्तरः विदुरस्तदभिप्रेत्य धृतराष्ट्रमभाषत राजन्निर्गम्यताम् शीघ्रम् पश्येदम् भयमागतम् प्रतिक्रिया न यस्येह कुतश्चित् कर्हिचित् प्रभो स एव भगवान् काल सर्वेषाम् न समागतः येन चैवाभिपन्नोऽयम् प्राणे प्रियतमैरपि जनः सद्यो वियुज्येत किमुतान्यर्धनादिभिः पितृभ्रातृसुहृत्पुत्रा हतास्ते विगतम् वयः आत्मा च जरयाग्रस्त परगेहमुपाससे अहो महीयसे जन्तो जीवितासायया भवान् भेमापवर्जितम् पिण्डम् अदत्ते गृहपालवत् अग्निर्सृष्टो दत्तश्च गरोदाराश्च दूषिताः हृतम् क्षेत्रम् धनम् येषाम् तद्दत्तैरसुभिः कियत् तस्यापि तव दोहोऽयम् कृपणस्य जजेविषो परत्यनिच्छतो जीर्णो जरया वाससि इव गतस्वार्थमिमम् देहम् विरक्तो मुक्तबन्धनः अविज्ञातगतिर्जह्यात् सवेधेर उदाहृतः यस्वकायात् परतो वेह जात निर्वेद आत्मवान् हृदि कृत्वा हरिम् गृहात् प्रवजेत् स नरोत्तमः अथो देचिम् दिशम् यातो स्वैरज्ञातगतिर्भवान् इतुर्वाक्प्रायश काल पुंसाम् गुणविकर्षणः एवम् राजा विदुरेणानुजेन प्रज्ञा चक्षुर्बोधित आजमेढ छित्त्वा स्वेषु स्नेहपाशान्द्रढिम्नो निश्चक्राम भ्रातृसन्दर्शताध्वा पतिम् प्रयान्तम् सुबलस्य पुत्रे पते प्रता चानुजगाम साध्वे हिमालयम् न्यस्तदण्डप्रहर्षम् मनस्विनामिव सत्सम्प्रहार अजातशत्रो कृतमेत्रो हुताग्ने विप्रान्नत्वा तिलगो भूमिरुक्मैः गृहम् प्रविष्टो गुरुवन्दनाय न चापशत् पितरौ सौबलिम् च तत्र सञ्जयमासेनम्
पपत्सोद्विग्नमानसः गावल्गणेन क्वनास्तास्तो वृद्धो हेनश्च नेत्रयो अम्बा च हतपुत्रार्ता पितृभ्यः क्व गतः सुहृत् अपि मय्यकृतप्रज्ञे हतबन्धुस्तभार्यया आञ्च समानशमलम् गङ्गायाम् दुःखितोऽप्यपत् पितर्यो परते पाण्डौ सर्वान्न सुहृदशशून् अरक्षताम् व्यसनता पितृभ्यो कगताभितः सूत उवाच कृपया स्नेहवैक्लव्यात् सूतो विरहकर्षितः आत्मेश्वरमक्षाणो न प्रत्याहात्पीडितः विमृज्याश्रूणि पाणिभ्याम् विष्टभ्यात्मानमात्मना अजातशत्रुम् प्रत्योचे प्रभो पादावनुस्मरन् सञ्जय उवाच नाहम् वेद व्यवसितम् पितृर्वकुलनन्दन गान्धार्या वा महाबाहो मुषितोऽस्मि महात्मभिः अथा जगाम भगवान् नारदः सह तुम्बरुः प्रत्युत्थाया विवाद्याः सानुजोऽभ्यर्चयन्निव युधिष्ठिर उवाच नाहम् वेद गतिम् पित्रौ भगवन् क्व गतावितः अम्बा बाहत पुत्रार्ता क्व गता च तपस्विनी कर्णधार इवापारे भगवान् पारदर्शकः अथा बभाषे भगवान् नारदो मुनिसत्तमः मा कञ्चन शुचौ राजन् यदेश्वरवशम् जगत् लोका सपाला यस्यै मे वहन्ति बलिमेषितुम् स संयत्ति भूतानि स एव वयोनक्ति च यथा गावो न से प्रोता तन्त्या बद्धा स्वदामभि वाक्तन्त्या नामभिर्बद्धा वहन्ति बलिमीषितुः यथा क्रीडोपस्कराणाम् संयोगमिव गाग्यः इच्छया क्रीडतु स्याताम् तथैवेषेच्छया नृणाम् यन्मन्यसे ध्रुवम् लोकम् अध्रुवम् वा न चोभयम् सर्वथा न हि शोच्यास्ते स्नेहादन्यत्र मोहजात् तस्माज्जय्यङ्गवैक्लव्यम् अज्ञानकृतमात्मनः कथम् त्वनाथा कृपणा वर्तेरस्ते च माम् विना कालकर्मगुणाधीनो देहोऽयम् पाञ्चभौतिकः कथमन्यास्तु गोपायेत् सर्पग्रस्तो यथा परम् अहस्तानि सहस्तानाम् अपदानि चतुष्पदाम् फल्गोनि तत्र महताम् जीवो जीवस्य जीवनम् तदिदम् भगवान् राजन् एक आत्मात्मना स्वदृक् अन्तरो नन्तरो भाते पश्यतम् माययो रुधा सोऽयमद्य महाराज भगवान् भूतभावनः कालरूपोऽवतीर्णोऽस्याम् अभवायसुरद्विषाम् निष्पादितम् देवकृत्यम् अवशेषम् प्रतीक्षते तावदयूयमवेच्छग्ध्वम् भवेत् यावदेहेश्वरः धृतराष्ट्रः सह भ्रात्रा गान्धार्या च स्वभार्यया दक्षिणेन हिमवत ऋषीणामाश्रयम् गतः स्तोत्रभिः सप्तभिर्या वै स्वर्धुने सप्तधाभ्यधात् सप्तानाम् प्रेतये नाना सप्तश्रोता प्रचक्षते स्नात्वानुसवनम् तस्मिन् भूत्वा चाग्निन्यथा विधे अभक्ष उपशान्तात्मा स आस्ते विगतैषणः जितासनो जितश्वास प्रत्याहृत षडेन्द्रियः हरिभावनया ध्वज तरज सत्त्वतमो मलः विज्ञानात्मनि संयोज क्षेत्रज्ञे प्रविलाप्यतम् ब्रह्मण्यात्मानमाधारे घटाम्बरविमाम्बरे ध्वस्तमाया गुणोदर्को निरुद्ध कर्णाशयः निवर्तिताखिलाहार आस्ते स्थाणुरविचाल्चलः तस्यान्तरायो मैवाभो सन्न्यस्ताखिलकर्मणः स वा अद्यतनात् राजन् परता पञ्चमे हनि कलेबरम् हास्यति स्वम् तच्च भस्मी भविष्यति दह्यमानेऽग्निभिर्देहे पत्यो पत्नी सहोत्तजे बहिः स्थिताः पतिम् साध्वे तमग्निमनुवेक्ष्यते विदुरस्तु तदाश्चर्यम् निशाम्य कुरु नन्दन हर्षशोकयुतस्तस्मात् गन्ता तीर्थनिषेवकः इत्युक्त्वाथ रुहत् स्वर्गम् नारदः सह तुम्बरो युधिष्ठिरो वचस्तस्य हृदि कृत्वा जहाञ्छुचः इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् प्रथमस्कन्धे नैमिषेयोपाख्याने 13 अध्यायः।